ఓం శ్రీ గురుభ్యో నమః. శ్రీమన్నారాయణీయం దశకం 39 యోగమాయా నయనాదివర్ణనం. భవంతమయముద్వహన్ యదుకులోద్వహో నిస్సరన్ దదర్శ గగనోచ్చలజ్జలభరాం కలిందాత్మజాం. అహో సలిలసంచయः स पुनः ऐन्द्रजालोदितः जलौघ इव तत्क्षणात् प्रपदमेयताम् आययौ. प्रसुप्तपशुपालिकां निभृतम् आरुदद्बालिकाम् अपावृतकवाटिकां पशुपवाटिकाम् आविशन्. भवन्तमयमर्पयन् प्रसवतल्पके तत्पदात् वहन् कपटकन्यकां स्वपुरमागतो वेगतः. ततस्त्वदनुजारवक्षपितनिद्रवेगद्रवद्भटोत्कर निवेदितप्रसववार्तयैव आर्तिमान्. विमुक्तचिकुरोत्करस्त्वरितम् आपतन् भोजराट् अतुष्ट इव दृष्टवान् भगिनिकाकरे कन्यकाम्. ध्रुवं कपटशालिनो मधुहरस्य माया भवेत् असाविति किशोरिकां भगिनिकाकरालिङ्गिताम्. द्विपो नलिनिकान्तरादिव मृणालिकामाक्षिपन् अयं त्वदनुजाम् अजाम् उपलपट्टके पिष्टवान्. ततो भवदुपासको झटिति मृत्युपाशादिव प्रमुच्य तरसैव सा समधिरूढरूपान्तरा. अधस्तलमजग्मुषी विकसदष्टबाहुस्फुरन् महायुधम् अहो गता किल विहाय सा दिद्युते. नृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्त्यतां ते हितम्. इति त्वदनुजा विभो खलमुदीर्य तं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी. प्रगे पुनः अगात्मजा वचनमीरिता भूभुजा प्रलम्बबकपूतना प्रमुखदानवा मानिनः. भवन्निधनकाम्यया जगति बभ्रमुर्निर्भयाः कुमारकविमारकाः किमिव दुष्करं निष्कृपैः. ततः पशुपमन्दिरे त्वयि मुकुन्द नन्दप्रिया प्रसूतिशयने शये रुदति किञ्चिदञ्चत्पदे. विबुध्य वनिता जनैः तनयसम्भवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम्. अहो खलु यशोदया नवकलाय चेतोहरं भवन्तम् अलमन्तिके प्रथमम् आपिबन्त्यादृशा. पुनस्तनभरं निजं सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिताः. भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्नाददात्. तथैव पशुपालकाः किमु न मङ्गलं ते निरे जगत्त्रतयमङ्गला त्वमिह पाहि माम् आमयात्.
श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्द. ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु.